श्रीबुद्धकवचम्। अस्य श्रीबुद्धकवचस्तोत्रस्य कात्यायन ऋषिः अनुष्टुप् छन्दः बुधो देवताय बीजं कविं शक्ति ॐ कीलकम्। बुध ग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् बुधा पुस्तहस्तश्च कुङ्कुमस्य समः द्योतिः। बुधं ज्ञानमयं सर्वं कुङ्कुमाभं चतुर्भुजम्। खड्गशूलगदापाणिं वरदाङ्गितमुद्रितम्। पीताम्बरधरं देवं पीतमाल्यानुलेपनम्। वज्राद्याभरणं चैव किरीटमुकुटोज्ज्वलम्। श्वेताश्वत्थमारूढं मेरुं चैव प्रदक्षिणम्। अथ कवचम्। बुधः पातु शिवदेशं सौम्य पातु च बालकम्। नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः। घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः। मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः। कटिं कालात्मजः पातु पातु सुरेश्वरः। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः। पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवचपुण्यः सर्वोपद्रवशान्तिदः। सर्वरोगप्रशमनः सर्वदुःखनिवारकः। आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः। बुधः पातु शिवदेशं सौम्य पातु च बालकम्। नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः। घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः। मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः। कटिं कालात्मजः पातु पातु सुरेश्वरः। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः। पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवचपुण्यः सर्वोपद्रवशान्तिदः। सर्वरोगप्रशमनः सर्वदुःखनिवारकः। आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः। बुधः पातु शिवदेशं सौम्य पातु च बालकम्। नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः। घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः। मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः। कटिं कालात्मजः पातु पातु सुरेश्वरः। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः। पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः। एषोऽपि कवचपुण्यः सर्वोपद्रवशान्तिदः। सर्वरोगप्रशमनः सर्वदुःखनिवारकः। आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः। बुधः पातु शिवदेशं सौम्य पातु च बालकम्। नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः। घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः। मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः। कटिं कालात्मजः पातु पातु सुरेश्वरः। जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः। पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः।
एषोऽपि कवच पुण्यः सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकं नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः एषोऽपि कवच पुण्यः सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकं नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः एषोऽपि कवच पुण्यः सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकं नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः एषोऽपि कवच पुण्यः सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकं नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः एषोऽपि कवच पुण्यः सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकं नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः
एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकम् नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकम् नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः बुधः पातु शिवदेशं सौम्य पातु च फालकम् नेत्रे ज्ञानमयः पातु श्रुति पातु विधुर्भवः घ्राणं गन्धधरः पातु भुजौ पुस्तकभूषितः मध्यं पातु सुराराध्यः पातु नाभिं खगेश्वरः कटिं कालात्मजः पातु पातु सुरेश्वरः जानुनी रोहिणी सूनु पातु जङ्घे फलप्रदः पादौ बाणासनः पातु पातु सौम्योऽखिलं वपुः एषोऽपि कवच पुण्य सर्वोपद्रवशान्तिदः सर्वरोगप्रशमनः सर्वदुःखनिवारकः आयुरारोग्यशुभदः पुत्रपौत्रप्रवर्धनः यः पठेत् कवचं दिव्यं शृणुयाद्वा समाहितः सर्वान् कामान् वाप्नोति दीर्घमायुश्च विन्दते इति श्रीब्रह्मवैवर्तपुराणे श्रीबुधकवचम्।